नूतनजलधररुचये गोपवधूटीदुकूलचौराय तस्मै कृष्णाय नमः संसारमहीरुहस्य बीजाय द्रव्यं गुणस्तथा कर्मसामान्यं सविशेषकं समवायस्तथा भावः पदार्थाः सप्तकीर्तिताः। कारिकावल्यां द्वितीयश्लोकः अभवत्। सद्यः तृतीयः श्लोकः। तृतीया कारिका क्षित्यप्तेजो मरुद्व्योमकालदिग्देहिनो मनः द्रव्याण्यथ गुणारूपम् इत्यादि अग्रे। रसोगन्धस्ततः परं यथा तर्कसंग्रहे पदार्थानां नाम्ना संकीर्तनम् उद्देशः कृतः, तद्वदेव अत्रापि आदिमकारिकायां सप्तपदार्थानां विभागः दर्शितः। इदानीं द्वितीयकारिकायां तत्र द्रव्याणि नव इति यथा तत्रोच्यते तदेव अत्र वक्ति। क्षित्यप्तेजो मरुद्व्योमकालदिग्देहिनो मनः द्रव्याणि नव। क्षितिः पृथिवी, अप आपः जलं, तेजः अग्निः तेजः तेजः पदार्थः, मरुत् वायुः, व्योम आकाशः, कालशब्देनैव कालः प्रोक्तः, दिगपि दिक् देशः, प्राची प्रतीचि इत्यादि दिक्। एवञ्च देही देहः अस्य अस्ति इति देही। अयं देहः कस्य अस्ति? आत्मनः अस्ति। अतः आत्मा देही इति चेत् आत्मा। देहस्य प्रतिसम्बन्धी देही आत्मा। एवञ्च मनः अन्तरिन्द्रियम् इति आहत्य नवद्रव्याणि। पदार्थाः सप्त। तत्र प्रथमः पदार्थः द्रव्यं। सः द्रव्यपदार्थः नवधा विभक्तः। पृथिव्यप्तेजो वायुवाकाशे इत्यादि इति द्रव्याणि नव। अथ गुणाः अथ अनन्तरं गुणाः रूपं रसो गन्धः। अथ गुणारूपं रसो गन्धस्ततः परं रसः गन्धः ततः परं स्पर्शसंख्यापरिमितिः। रूपरसगन्धस्पर्शसंख्यापरिमाणपृथक्त्व परिमाणमेव परिमितिः। परिमाण पृथक्त्व संयोग विभागः। पृथक्त्वं च ततः परम् अनन्तरम् इत्यर्थः। च संयोगश्च विभागश्च। संयोगविभागपरत्वापरत्वमेव परत्वञ्चापरत्वकम्। अनुष्टुप् श्लोके एव तेषां योजना कृता। गुणानां परत्वञ्चापरत्वकं बुद्धिः सुखं दुःखमिच्छा द्वेषो यत्नो गुरुत्वकं। बुद्धिसुखदुःखेच्छा द्वेषप्रयत्न। परत्वापरत्वगुरुत्वद्रवत्व इत्यस्ति तत्र गुरुत्वद्रवत्वे अनन्तरं द्वेषो यत्नो गुरुत्वकं द्रवत्वं। द्वेषप्रयत्न धर्माधर्मसंस्काराः मध्ये संख्यापरिमाणपृथक्त्वसंयोगविभागपरत्वापरत्वगुरुत्वद्रवत्वस्नेह। गुरुत्वं द्रवत्वं स्नेहः एतेषां त्रयाणां द्वेषो यत्नः। यत्नो नाम प्रयत्नः। तदनन्तरं वक्ति
सुखं दुःखं सोऽपि गुणः। सः सुखी चेत् सुखरूपगुणवान्, अहं दुःखी चेत् दुःखरूपगुणवान् इत्यर्थः। इच्छा इच्छति इति। द्वेष्टि इति प्रतीतिः द्वेषः। सः मां द्वेष्टि इत्यादि व्यवहारे योऽयं द्वेषः विषयः। द्वेषो यत्नो गुरुत्वकं द्रवत्वं स्नेह संस्कारौ इत्युक्तं। कौ धर्माधर्मौ संस्कारौ अनन्तरम् अदृष्टं। धर्माधर्म संस्काराः स्नेह शब्द बुद्धि सुख दुःखेच्छा द्वेष प्रयत्न धर्माधर्म संस्काराः। धर्माधर्म रूप संस्कार, धर्माधर्मः अनन्तरं संस्कारः। धर्माधर्मौ एवं संस्कारः। ततश्च अदृष्टम्, अदृष्टशब्देन धर्माधर्मौ, संस्कारशब्देन वेगः भावना स्थितिस्थापना। क्षम्यता, संस्कारः चेत् वेगः भावना, भावनाख्यसंस्कारः आत्मनि, एवञ्च वेगः इति अपरः एकः संस्कारः। एवं स्थितिस्थापकः इति संस्कारः पृथिव्यां भवति। संस्कारशब्देन तस्य ग्रहणम्, एवम् अदृष्टशब्देन धर्माधर्मयोः ग्रहणम्। अदृष्टम् शब्द एव च इति द्रव्यगुणकर्मसाम रूपरसगन्धस्पर्शसंख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व द्रवत्व स्नेह शब्द इति तत्र अस्ति। सः शब्दः अन्ते आगतः, अतः शब्द एव च। एवं रूपेण 24 गुणाः यद्वाक्ये गद्यरूपेण तत्र प्रोक्तं तदेव अत्र श्लोकरूपेण अनुष्टुप् छन्दसि उपपादनं कृतं। कारिकात्रयं, कारिकात्रयेण गुणानां नाम्ना संग्रहः कृतः, उद्देशः कृतः। पदार्थाः 7, तत्र पदार्थानां मध्ये प्रथमः पदार्थः द्रव्यं, तद्द्रव्यं 9विधं क्षित्यप्तेजो इत्यादिना। द्वितीयः पदार्थः गुणः, स च गुणाख्यः पदार्थः 24 संख्याकः। 24 संख्याकः इत्युक्तं खलु। केते इति चेत् रूपं रसो गन्धः इत्यादि रूपेण प्रोक्तम्। कारिकारूपेण वर्तते, अतः कण्ठस्थीकरणं सुलभं, ग्रहणमपि सुलभं भवति, स्मृतिः शीघ्रं भवति। एवं तृतीयः पदार्थः कर्म, द्रव्यगुणकर्म इति। तत्कर्म अपि 5विधम्। उत्क्षेपणापक्षेपणा कुञ्चनप्रसारणगमनानि पञ्चकर्माणि इत्युक्तं खलु। तदेव अत्र उत्क्षेपणं ततः अपक्षेपणं तथा आकुञ्चनं प्रसारणं च गमनम्। उत्क्षेपण अपक्षेपण आकुञ्चन प्रसारण गमन, एवं एतानि कर्माणि 5। ऊर्ध्वं गच्छति, अधो गच्छति, वर्तुलाकारेण गच्छति, विकासं प्राप्नोति, संकुचितं भवति।
तावदेव। वस्तुतः सर्वं गमनमेव, परन्तु अस्माकं बुद्धौ विशदता भवेत्, बुद्धिवैशद्याय। उत्क्षेपणमिति चेत् उपरि गच्छति, अपक्षेपणमिति चेत् अधो गच्छति। गच्छति इत्येतत् तु अस्ति एव खलु, सर्वं गमनमेव। तथापि ऊर्ध्वगमनम्, अधोगमनं, तिर्यग्गमनं, आकुञ्चनगमनं, सङ्कुचितदेशे गमनं, विकसितदेशे गमनम् इत्येवं रूपेण गमनस्यैव विभिन्नप्रकारः अयं वस्तुतः। तथापि पञ्चधा इति बुद्धिवैशद्याय उपपाद्यते इत्यर्थः। एवं भ्रमणं, रेचनं, जलं वा मुखे संस्थाप्य बहिः निष्कास्यते, तत् रेचनम्। एकस्मिन् स्यूते जलं भवति, तत् एकं रन्ध्रं क्रियते चेत् बहिर्निर्गच्छति, तत् रेचनं। मूत्रविसर्जनादिषु रेचनं भवति। अजीर्णं यदा भवति तदानीं मुखात् रेचनं भवति। रेचनम्। एवं स्यन्दनं, प्रवाहः, ऊर्ध्वगमनं, ज्वलनम्, ऊर्ध्वज्वलनं। चुल्लिकायाम् अग्नेः ज्वलनं भवति खलु, उपरि उपरि गच्छति। अग्निकुण्डेपि अग्निः उपरि ज्वलते, तत् ऊर्ध्वज्वलनं। तिर्यग्गमनम् एवमेव गच्छति। प्राणिनः, चतुष्पात् प्राणिनः, मर्कटः, अश्वः, गजः, गौः, तिर्यग् गच्छति, तत् तिर्यग्गमनं। परन्तु सर्वमपि गमनस्यैव अवान्तरविभागः, एकः भेदः। अतः एतत् सर्वमपि गमनादेव लभ्यते। भ्रमणं, रेचनं, स्यन्दनम्, ऊर्ध्वज्वलनम् इत्येवं रूपेण पृथक् पृथगपि वक्तुं शक्यते। परन्तु एतेषां सर्वेषामपि भ्रमणे एव गमने एव अन्तर्भावः। एवम् उत्क्षेपण अपक्षेपणादीनामपि गमने एव अन्तर्भावः। तर्हि क्रिया इति चेत् गमनम् इत्यर्थः, कर्म इति चेत् गमनम् इत्यर्थः। परन्तु बुद्धिवैशद्याय पञ्चधा विभज्य दर्शितम् इत्यर्थः। बुद्धिवैशद्याय दशधा अपि विभज्य उच्यते चेदपि क्लेशो नास्ति। गमनादेव लभ्यते। अनन्तरं सामान्यपदार्थः, कर्म अनन्तरं सामान्यं। सामान्यं द्विविधं। सामान्यं नाम जातिः, समानानां भावः। समानेषु पदार्थेषु विद्यमानः कश्चन धर्मः। वयं सर्वेपि मनुष्याः समानाः। समानेषु मनुष्येषु मनुष्यत्वं धर्मः, जातिः। समानेषु ब्राह्मणेषु ब्राह्मणत्वं धर्मः, जातिः। समानेषु साधुषु साधुत्वं धर्मः, जातिः। समान आकारविशिष्टेषु पुस्तकेषु पुस्तकत्वं समानो धर्मः, तज्जातिः। समानेषु वस्त्रेषु वस्त्रत्वं धर्मः, वस्त्रत्वं जातिः। घटे घटत्वं, पटे पटत्वं, कुड्ये कुड्यत्वं, चक्षुषि चक्षुष्त्वं, पुरुषे पुरुषत्वं, स्त्रीषु स्त्रीत्वं, उपनेत्रे उपनेत्रत्वं, काञ्चने काञ्चनत्वं, सुवर्णे सुवर्णत्वं, रजते रजतत्वं धर्मः। तदेव सामान्यं धर्मः
जातिः तत् द्विविधं परञ्च परमेव च। परजातिः अपरजातिः इति द्विविधा। पराजातिः इत्येतत् अधिकदेशवृत्तिजातिः, अपराजातिः इत्येतत् अल्पदेशवृत्तिजातिः। पुस्तकत्वं पुस्तकमात्रे अस्ति, पृथिवीत्वं पुस्तके पटे मयि उपनेत्रे सर्वत्रापि अस्ति। अतः पुस्तकत्वं पृथिवीत्वापेक्षया अपराजातिः, पृथिवीत्वं पुस्तकत्वापेक्षया पराजातिः। पराजातिः नाम अधिकदेशवृत्तिः जातिः, अपराजातिः चेत् अल्पदेशवृत्तिः जातिः। परापरमेव च। परत्वम् अपरत्वम् इति जातौ द्वैविध्यं, सामान्यं द्विविधं। परापरमेव च। द्रव्ये गुणे कर्मणि च विद्यमाना काचन जातिः सा सत्ताजातिः, सत्तापरतयोच्यते। सत्तापेक्षया पराजातिः अन्या नास्ति। किमर्थमिति चेत् द्रव्ये 9 गुणे 24 कर्मणि 5 अपि विद्यते सत्ताजातिः, अतः सत्तापरतयोच्यते। परभिन्ना या जातिः, परापेक्षया भिन्ना या जातिः वर्तते सा जातिः अपरा इत्युच्यते, नाम अल्पदेशवर्तिः जातिः इत्यर्थः। अधिकदेशवृत्तिजात्यपेक्षया भिन्ना जातिः अल्पदेशवृत्तिजातिः नाम अपराजातिः इत्यर्थः। यथा घटत्वम् अपराजातिः, पृथिवीत्वं पराजातिः। द्रव्यत्वं गुणत्वं कर्मत्वं पराजातिः, द्रव्यत्वं गुणत्वं कर्मत्वं अपरापि जातिः। सत्तापेक्षया अपराजातिः, पृथिवीत्वापेक्षया पराजातिः। अतः द्रव्यत्वं गुणत्वं कर्मत्वं परापि भवति अपरापि भवति, अत उक्तं परापरतयोच्यते। पराजातिः इत्यपि उच्यते, अपराजातिः इत्यपि उच्यते। नाम परत्वम् अपरत्वम् उभयं वर्तते इत्यर्थः। कस्मिंश्चित् मनुष्यत्वमपि अस्ति, ब्राह्मणत्वमपि भवति खलु। कस्मिंश्चित् मनुष्यत्वमपि अस्ति, क्षत्रियत्वमपि अस्ति। एवं जातिद्वयं धर्मद्वयं भवति। एका जातिः व्यापकजातिः, अपरा जातिः व्याप्यजातिः। व्यापकत्वात् परापि स्यात्, व्याप्यत्वादपरापि च। तदेव उक्तं। परानामका अपरानामका इति चेत् व्यापकजातिः पराजातिः, अव्यापकजातिः अपराजातिः। व्यापक इति चेत् अधिकदेशवृत्ति, अव्यापक इति चेत् व्यापको नास्ति, व्यापकात् भिन्नः अव्यापकः अल्पदेशवृत्तिः इत्यर्थः। व्यापकत्वात् परापि स्यात्, व्याप्यत्वात् अपरापि च इति व्याप्याव्याप्यरूपेण परापररूपेण जातिः द्विविधा भवति। व्यापकत्वात् परापि स्यात्, व्याप्यत्वात् परापि च इति जातिः सामान्यं। सामान्यानन्तरं विशेषः। द्रव्यगुणकर्मसामान्यविशेष। विशेषः अपि एकः पदार्थः। कः विशेषः? विशेषः अन्त्यः, विशेषः नित्यद्रव्यवृत्तिः। नित्यद्रव्यवृत्तिः विशेषः इति परिकीर्तितः।
नित्येषु द्रव्येषु वर्तते। नित्यद्रव्याणि कानि? द्रव्याणि नव। तत्र नित्यद्रव्याणि कानि? पृथिव्यप्तेजो वायुपरमाणवः आकाशादिपञ्चकं नित्यद्रव्याणि। आकाशं नित्यं, कालः नित्यं, नित्यं नित्यः, दिक् नित्या, देही आत्मा नित्यः, मनः नित्यं। पृथिव्यप्तेजो वायुपरमाणवः नित्याः। तेषु परमाणुषु विशेषः अस्ति नित्यद्रव्यवृत्तिः। नित्यद्रव्येषु परमाणुषु चेत् कुत्र भवति? परमाणुः अन्त्यः भवति, अन्ते भवः अन्त्यः। इदं वस्त्रं तन्तुभिः भवति, तन्तुः तन्तु अंशैः भवति, तन्तुकणैः भवति, कार्पासैः भवति, कार्पासकणैः भवति। कार्पासकणसमुदायेन कार्पासः, कार्पासेन तन्तुः, तन्तुना अतः कार्पासकणेषु अणुषु विद्यमानः विशेषः। अतः अन्त्यवृत्तिः, अन्ते भवः अन्त्यः, अन्ते वृत्तिः अन्त्यः। अवयवसमुदायस्य अन्ते घटः कपालिकया भवति, कपालिका कपालेन भवति, कपालः कपालिकया भवति, कपालिका तदवयवैः भवति, तदवयवः तदवयवैः भवति। एवं पञ्चाणुकः चतुर्णुकेन, चतुर्णुकं त्र्यणुकेन, त्र्यणुकं द्व्यणुकेन, द्व्यणुकं परमाणुना उत्पन्नो भवति। तादृशपरमाणुषु विद्यमानः धर्मः अन्ते भवः विशेषः। अतः विशेषाख्यः अपि कश्चन धर्मः अङ्गीकार्यः, यः परमाणुषु एव विद्यमानः, नाम नित्यद्रव्येषु विद्यमानः। तदेव उक्तम् अन्त्यः नित्यद्रव्यवृत्तिः विशेषः इति परिकीर्तितः। नित्यद्रव्यवृत्तित्वं विशेषस्य लक्षणम्। अन्त्यो नित्यद्रव्यवृत्तिः विशेषः परिकीर्तितः। द्रव्यगुणकर्मसामान्यविशेष अनन्तरं समवायः। घटादीनां कपालादौ द्रव्येषु गुणकर्मणोः तेषु जातेश्च सम्बन्धः समवायः प्रकीर्तितः। समवायः सम्बन्धः प्रकीर्तितः तत्रय। यथा विशेषः धर्मः सामान्यं धर्मः, तथा समवायः सम्बन्धः। यथा मम आसनेन सह संयोगः सम्बन्धः, एवं द्वयोः सम्बन्धः एव समवायः। कयोः? घटादीनां कपालादौ, घटस्य कपालेन सह सम्बन्धः समवायः प्रकीर्तितः। तन्तूनां पटेन सह सम्बन्धः समवायः। मम हस्तस्य शरीरेण सह सम्बन्धः समवायः। पत्राणां पुस्तकेन सह सम्बन्धः समवायः। नाम अवयव अवयविनोः सम्बन्धः। तर्कसङ्ग्रहे अवयवावयविनौ गुणगुणिनौ क्रिया क्रियावन्तौ जातिव्यक्ति इति
पंच अयुतसिद्धाः प्रोक्ताः। तदेव अत्र वक्ति घटादीनां कपालादौ। कपालः अवयवः कस्य घटस्य, घटः अवयवी, यतः अवयविनः अवयवेन सह सम्बन्धः समवायः। एवं द्रव्येषु गुणकर्मणोः सम्बन्धः समवायः। गुणः गुणिनी अस्ति, द्रव्ये वर्तते। रूपं पुस्तके अस्ति, रसः मिठाई मध्ये अस्ति, मधुरभक्षणे। गन्धः सुगन्धः पुष्पेषु वर्तते। पुष्पं द्रव्यं, मैसूक् द्रव्यं, रूपं वस्त्रे अस्ति, वस्त्रं द्रव्यं। वस्त्रमन्यत् वस्त्रगतरूपमन्यत्, यतोहि रूपमिति उच्यते खलु। यतोहि इदं वस्त्रं श्वेतं वस्त्रम् इति, तद्वस्त्रं काषायवस्त्रम् इति, एतद्वस्त्रं नीलवस्त्रम् इति। अतः वर्णः भिन्नः, वर्णः अन्यः, वस्तु अन्यत्। अतः वस्त्रेण सह रूपस्य सम्बन्धः कः इति चेत् सः सम्बन्धः समवायः। अत्रैव क्रिया भवति। आच्छादनं करोमि, क्रिया उद्भवति। अहम् इतः गच्छामि, गमनं जायते मयि। अतः गमनक्रिया मयि समवायेन वर्तते। तदेव द्रव्येषु गुणकर्मणोः सम्बन्धः समवायः प्रकीर्तितः। तेषु पूर्वोक्तेषु त्रिषु तेषु द्रव्यगुणकर्मसु इत्यर्थः। द्रव्ये गुणकर्मणोः तेषु इति चेत् द्रव्यगुणकर्मसु जातेः सम्बन्धः। जातिः द्रव्ये गुणे कर्मणि वा भवति। द्रव्ये द्रव्यत्वं जातिः, गुणे गुणत्वं जातिः, कर्मणि कर्मत्वं जातिः, उत्क्षेपणत्वं जातिः, अपक्षेपणत्वं जातिः, रूपत्वं जातिः, श्वेतत्वं जातिः, संस्कारत्वं जातिः, घटत्वं पटत्वं पुस्तकत्वं मनुष्यत्वं सर्वं जातिः। तेषु द्रव्यगुणकर्मसु सम्बन्धः यो भवति, सः अपि समवायः। तेषु जातेश्च सम्बन्धः समवायः प्रकीर्तितः। घटादीनां कपालादौ द्रव्येषु गुणकर्मणोः तेषु जातेश्च सम्बन्धः इति समवायः पदार्थः। अनन्तरम् अन्तिमः सप्तमः पदार्थः अभावः। अभावस्तु द्विधा। किमिति? संसर्गाभावः, अन्योन्याभावः इति। तत्र चतुर्धा अभावः इत्युक्तम्। अत्र आदौ द्विविधः इत्युक्त्वा यत् संसर्गाभावः अन्योन्याभावः इति। संसर्गाभावः त्रिविधः इत्युच्यते। संसर्गाभावः त्रिविधः, एवञ्च अन्योन्याभावः एकः, आहत्य चतुर्विधः इति तत्र तर्कसङ्ग्रहे। तच्चत्वारि एव, चत्वारि द्विधा विभज्य प्रथमे विभागत्रयं दर्शितम्, आहत्य चत्वारि एव भवति। अभावस्तु द्विधा संसर्गान्योन्याभावभेदतः। संसर्गाभावः त्रिविधः, प्रागभावस्तथा त्वंसोऽप्यत्यन्ताभावभयो च। एवं त्रैविध्यमापन्नः संसर्गाभावः इष्यते। एवं संसर्गाभावः द्विविधः भवति, त्रिविधः भवति। संसर्गाभावः प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः इति। संसर्गः सम्बन्धः, कालेन सह सम्बन्धः। पूर्वकालेन सह सम्बन्धः अभावस्य, प्रागभावः। पश्चात्कालेन सह, भविष्यत्कालेन सह सम्बन्धः। अतः सः संसर्गाभावः प्रध्वंसाभावः। वर्तमानकालेन सह सम्बन्धः
संसर्गः सः अभावः अत्यन्ताभावः इति त्रिविधः अभावः। कः संसर्गाभावः। चतुर्थः अन्योन्याभावः परस्परमभावः। पुस्तकं वस्त्रं न, अहं सः न, गणकयन्त्रं मोबैल् न, उपनेत्रं नेत्रं न, उपनेत्रं वस्त्रं न। उपनेत्रं वस्त्रं न इति चेत् कोऽर्थः? उपनेत्रे वस्त्रभेदः अस्ति, उपवस्त्रे उपनेत्रभेदः अस्ति, मयि तव भेदः अस्ति, त्वयि मम भेदः वर्तते। अन्योन्याभावः नाम भेदः, परस्परम् अभावः। सः भेदरूपः, सः अभावरूपः। भेदः एकविधः अन्योन्याभावः इति, अभावः त्रिविधः संसर्गाभावः इति। किमिति? प्रागभावः, प्रध्वंसाभावः, अन्योन्याभावः, अत्यन्ताभावः इति। एवं त्रैविध्यमापन्नः संसर्गाभावयिष्यते इति सप्तपदार्थानां विभागः दर्शितः। सप्तपदार्थानाम् उद्देशः पूर्णः। अनन्तरं प्रत्येकस्य निरूपणम् इदानीं कर्तव्यम्। द्रव्ये नवद्रव्याणि एकैकं द्रव्यमपि स्वीकृत्य तस्य लक्षणं परीक्षा सर्वं वक्तव्यं। का नाम पृथिवी? पृथिव्याः लक्षणं किम्? पृथिव्याः लक्षणं सम्भवति वा न वा? न भवति चेत् किमर्थं न भवति? तर्हि परिष्कारः किं कार्यः? सा पृथिवी कतिविधा इत्यादि तत्र गन्धवती पृथिवी इत्यारभ्य उपपादितं खलु, तदेव अग्रे अत्र कारिकारूपेण स्वीकृत्य उपपादयति। तत्पूर्वम् एतेषां सप्तानां पदार्थानां सर्वेषां समानधर्मः कः वर्तते? तदग्रे विविच्य अनन्तरमेव द्रव्यादीनां पदार्थविभागादीनां विषये चिन्तयति। तत् अग्रिमे वर्गे पश्यामः। साधर्म्यवैधर्म्यप्रकरणं सप्तानामपि साधर्म्यं ज्ञेयत्वादिकमुच्यते इत्यादि। एतावत्पर्यन्तं मूलकारिकायाः साधारण अर्थानुसन्धानम् अस्माभिः कृतम्। अग्रेपि शीघ्रं प्रत्यक्षखण्डान्तं कारिकादीनां साधारण अर्थानुसन्धानं परिपूरयामः। अनन्तरं निजनिर्मितकारिकावलीम् इत्यारभ्य मुक्तावल्याः अनुसन्धानं कर्तुम् आरभामहे। जय श्री स्वामिनारायण।